नम आस्येष्णाय च सर्वाय च संसृष्टं धर्मव्यं समाकृस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा ओम ह्रीं नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खेम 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं दधाना वृधे शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खेम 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा ओम नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा ओम नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतमस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा ओम नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा ओम नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा नम आस्येष्णाय च सुरधाय च संसृष्टं धर्मव्यं समाकुरुतस्मभ्यां दत्तां वर्णस्य मन्योः भीयं ददाना वृधेषु शत्रुवः पराजितासो परिणीयन्ताम् ओम ह्रीं हरिमर्कटमर्कटाय खें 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 स्वाहा
नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः बियं ददाना वृदेशत्रवः पराजिता सुपरिहिन्तां ओम ह्रीं हरिवर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं दधाना वृधे क्षत्रवः पराजिता सुप्रहिन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं दधाना वृधे क्षत्रवः पराजिता सुप्रहिन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसृष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा ओम नमः आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा ओम नमः आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नमः आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संसुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधयेषु शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा ओम नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः पराजिता स्वप्निन्ताम् ओम ह्रीं हरिमर्कणमर्कणाय खें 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 स्वाहा नम आस्तेष्णाय सहस्रधाय च संतुष्टं धर्मव्यं समाकुरुस्मभ्यां दत्तामृणस्य मन्योः भयं ददाना वृधे शत्रवः